जय श्री राम, जय जय श्री राम, जय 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 श्री राम, जय श्री राम। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां मयग्रीशादिभ्यो नमो नमः। नमो विघ्नसे तस्मै नारायणतनो भवे। येन स्रते समालोच्य स्तोत्रं हरिवरङ्कृतं श्रीलक्ष्मीवल्लभारम्भां विघ्नो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। देवराजदयापात्रं देभक्त्यादिगुणार्णवम् बृह्मादिवनिर्माण्यं वन्दे श्रीविघ्नोमनिम्। ॐ अयं मुहूर्तः शुभमुहूर्तोऽस्तु मृतैतु। ॐ याः फलिनीर्या अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चं त्वगुं महसः। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव सर्वदा सर्वकार्येषु नास्ति तेषां मंगलम्। येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः। येषामिन्देवरस्याम हृदयस्थ जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वन्दामहे महेशान चण्डको दण्डखण्डनं जानकी हृदयानन्दं चन्दनं गगनं यस्यद्विरदवक्त्राद्याः पारिषद्याः परश्शतं सततं विश्वाक्षरं तमाश्रये। श्रौतस्मार्तात्मिकं कर्म निखिलं येन सूत्रितं शूद्राणामन्यक्लप्तानां नेत्रं यच्च स्थिरीकृतं नारायणः पिता यस्य माता चापि हरिप्रिया तस्मै श्रीगुरवे नमः। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीमते विकनसे नमः। भृगुमरीच्यत्रिकश्यपेभ्यो नमः। नमः सदसे नमः सदसस्पतये नमः सखीनां पुराणानां चक्षुषे नमो दिवे नमः पृथिव्यै
मे गोपाय ये च सभ्या सभासदः सर्वमायुरुपासता ॐ भगवतस्तेजसा भगवता अनुगृहीतो भगवन्ध्यात्वा तद्भगवान् अनुमन्यताम् ये चात्र निवसन्ति ते देवता भुवि सन्ततम् ये भूता विघ्नकर्तारस्ते गच्छन्त्वाग्नया हरे पृथिव्याः मेरपृष्ठऋषिः श्रीकूर्मो देवता पृथ्वीत्वया धृता लोका देवी त्वं विष्णुना धृता आशेष जगदाधारमनन्तं कूर्मरूपिणम् अम्मनन्दासनाय नमः विमलासनाय नमः इति भूशुद्धिं कृत्वा क्षम्या ओम ऋग्वेदः प्रीणातु यजुर्वेदः प्रीणातु सामवेदः प्रीणातु अथर्ववेदः प्रीणातु इतिहासवेदः प्रीणातु चन्द्रमा प्रीणातु महेश्वरः प्रीणातु आदित्यः प्रीणातु सोमः प्रीणातु दिशः प्रीणन्तु दिशः प्रीणन्तु वायुः प्रीणातु वायुः प्रीणातु इन्द्रः प्रीणातु इन्द्रः प्रीणातु विष्णुः प्रीणातु अग्निः प्रीणातु हरये श्रीकृष्ण परब्रह्मणे श्रीकृष्ण परब्रह्मणे नमो नमः प्रणवस्य परब्रह्म ऋषिः दैवी गायत्री छन्दः परमात्मा देवता प्राणायामे विनियोगः ప్రాణాయామం చేయండి ముక్కు పట్టుకొని కుడి ముక్కులోంచి గాలి పీల్చి ఛాతీలో బంధించి ఎడమ ముక్కులోంచి విడిచిపెట్టండి అలా 3 సార్లు చేయండి ఓం భూః ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ఓం ఓమాపో జ్యోతిరసోమతం బ్రహ్మభూద్భవస్వరం భగవదనుజ్ఞాయ భగవత్కైంకర్యార్థం శుభాభ్యాం శుభేషు మనభ్యుదయ ముహూర్తే శ్రీమహావిష్ణు అనుజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయవరాద్దే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే అష్టావింశత్మహాయుగే కలియుగే ప్రథమపాదే జంబూద్వీపే భర్యోర్మధ్యదేశే భగవదాలయే భగవద్భాగవతాచార్యాణాం సన్నిధో अस्मिन् वर्तमानेन व्यावहारिकचन्द्रमानेन प्रभवादि 6 संवत्सराणां मध्ये श्रीक्रोधिनाम संवत्सरे उत्तरायणे वसन्तऋतौ चैत्रमासे शुक्लपक्षे पौर्णम्यान्तितो वासरः ओम भौमवासरः शुभनक्षत्र शुभयोग शुभकररातपञ्चविग्रहे अर्चावताररूपेण विष्णुपुरुषसच्चाच्युतनृद्धनाभिः अवतारस्य वासिष्ठमैत्रावरुणकौण्डिन्यत्रयाऋषेयप्रवरान्वितान् वसिष्ठसगोत्रोद्भवस्य श्रीहनुमत्सीतालक्ष्मणसमेत श्रीरामचन्द्रदेवतामुद्दिश्य रामचन्द्र नाम्यां कौण्डिन्यसगोत्रोद्भवस्य वेङ्कटरमणमूर्तिधर्मूर्ते कलावती नाम्यां अनुराधानाम्यां भारद्वासगोत्रोद्भवस्य अच्युतरामायणाम्देश्य धर्मवती नाम्यां माणिक्यलक्ष्मी मनोरमनाम्यां श्रीवत्सलगोत्रोद्भवस्य अच्युतरामादेश्य धर्मवती नाम शर्मिला नाम्यां धनुञ्जय गोत्रोद्भवस्य नरसिंहराजनामदेश्य धर्मवती नाम्यां लावण्या नाम्यां हरिदासगोत्रोद्भवस्य श्रीकृष्णमूर्ति स्वामीनाथन नामदेश्य धर्मवती नाम्यां ललिता नाम्यां धर्मपत्नी लक्ष्मी पार्वती नाम्यां पुलिगोत्रोद्भवस्य पुंडरीकाक्षनां धर्मपत्नी सुभाषिनी नामदेश्य भारद्वासगोत्रोद्भवस्य शेषगिरिराव धर्मपत्नीं सरिता नाम्यां भारद्वासगोत्रोद्भवस्य उदयभास्करं धर्मपत्नी सुधा नाम्यां हरिदासगोत्रोद्भवस्य सत्यश्रीनिवास प्रसादं धर्मपत्नी राधिका नाम्यां रघुकुलगोत्रोद्भवस्य मधुनां धर्मपत्नी कुसुमा नाम्यां ब्रह्मर्षिगोत्रोद्भवस्य प्रभाकर नामदेश्य धर्मपत्नी शारदा नाम्यां
కౌశిక సుగోత్రోద్భవ రమేష్ బాబు ధనపత్ని శశికళ నామ్యాం వస్త్రకుల గోత్రోద్భవ శ్రీనివాసన ధనపత్ని వెంకట సుకన్యానాం దేశ్య హరికిరణ్ నాగదేవి స్పందనాం మంత్రికుల గోత్రోద్భవ లక్ష్మణరావు ధనపత్ని ప్రవీణానామ్యాం కౌశిక సుగోత్రోద్భవస్య वेंकट रामकृष्ण कौंडिन्य गोत्रोद्भव पूर्णानंद शर्मनाम धर्मपत्नी भवानी नाम या मित्रकुल गोत्रोद्भव कनकशेखर धर्मपत्नी हिमावत नाम देश सुकुमार गोत्र श्रीनिवासराव श्रीलक्ष्मी नाम या सुखमहर्षि नाम देश सावार्धवाद साई गणपति सुब्रह्मण्य नाम आशीष नाम देश समुद्रकुल महालक्ष्मी नाम सूर्यनाम जनकुल गोत्रोद्भव वेंकट कृष्ण गणेश त्यागराज नाम देश सहकुटुंबान् समात्रगस्य शाण्डिल्य गोत्रोद्भव कौटिल्य नाम देशाः తర్వాత పూజా నామ యాన్ సహ కుటుంబానాం సపుత్రక సబాంధవస్యాః అందరూ కూడా నేను చెప్పిన విధంగా చెప్పండి అందరూ కూడా మయా సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య వృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ ఫల సిద్ధ్యర్థం లోక కళ్యాణార్థం అస్మిన్ దినే సాయాహ్నే కరిష్య మానస్య హనుమత్ సీతా లక్ష్మణ సమేత రామచంద్ర స్వామినః అనుగ్రహ సిద్ధ్యర్థం కరిష్య మానస్య వైవాహిక కళ్యాణ మహోత్సవ సర్వకర్మ అహం ఆచార్య ముఖేన కారయిష్యే సర్వం శ్రీ రామచంద్ర పాదుకార్పణమస్తు. వాళ్ళందరూ కూడా స్వామివారికి నమస్కారం చేసుకోండి. తదంగత్వేన తదాదౌ శుద్ధ్యర్థం వృద్ధ్యర్థం శాంత్యర్థం అభ్యుదయార్థం చ మహాజనైః సహ స్వస్తి పుణ్యాహం కరిష్యన్ ఆదౌ నిర్విఘ్నేన పరిసమావాప్త్యర్థం విశ్వక్సేనారాధనం కరిష్యే. ఓం విశ్వక్సేనం సకల విబుధ ప్రౌఢసైన్యాదినాదం ముద్రాచక్రే करदलयुगे शङ्खदण्डौ दधानं मेघश्यामं सफलमगतं वेदवस्त्रं शुभाङ्गं ध्यायेदेवं विजतजनितं सूत्रवत्या समेतं विश्वक्से नमशेष निर्जरमहासेनाधिनाथं चतुर्बाहुं शङ्खसुदरसने च तदतं शक्तिं च दण्डं करैः श्यामं रत्नकिरीटकुण्डलधरं पीताम्बरालङ्कृतं वन्दे सूत्रवतीदयासहजनं वैवस्वदाशामुखम्. ओमाग्नेयो यस्मात् यजामहे त्वा विश्वे सदात्तं महितो नु शम्भो प्रैषामदीसो विबुधानामनादिः आयातु भगवान् दिव्योदां तस्यान्तो जनप्रियः पुरुषस्य गणः सूत्रवती च या सह योजितः परं सह देवताभिरनुमन्यता नित्यं वृषभिश्चानुगामिनं शान्तं भगवन्तं ओम विश्वक्से नमावाहयामि ओम शान्तमावाहयामि ओम हरमावाहयामि ओम अमितमावाहयामि ओम नित्यानपाय नमावाहयामि ओम तत्पत्नी सूत्रवतीमावाहयामि वामे जयामावाहयामि सूत्रवती जया समेत श्री विश्वक्सेनाय नमः. ओम लं ओम हं ओम यं ओम रं ओम वं सूत्रवती जया सहित श्री विश्वक्सेनाय नमः. पुष्पेण अक्षतेन आसनं परिकल्पयामि सूत्रवती जया सहित श्री विश्वक्सेनाय नमः. प्रणामं समर्पयामि प्रार्थनां समर्पयामि. आज्ञेयो यस्मात् भुजामहे त्वा विश्वे सदात्तं महितो न शम्भो वैराजं ते सुहृतं निधत्ताम्. सूत्रवती जया सहित श्री विश्वक्सेनाय शुद्धोदक स्नानं समर्पयामि. प्लोतेन विमृजामि प्लोतवस्त्रोत्तरीयाद्यलङ्करणार्थम् आभरणार्थं पुष्पाणि समर्पयामि.
अक्षतान् समर्पयामि तद्बीजं तस्य हृदये सन्न्यस्यामि ॐ विं ॐ सु ॐ जं अप्सरस्सु योगं धोगं धर्वेषु च यद्यजः दैवो यो मानुषो गन्धस्समा गन्धस्सुरवित्तुषदा सूत्रवती जया सहित श्री विश्वक्सेनाय नमः दिव्यश्री चन्दनं समर्पयामि तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सूत्रवती जया समेत श्री विश्वक्षेनाय नमः पुष्पं परिकल्पयामि ॐ विश्वक्सेनाय नमः ॐ शान्ताय नमः ॐ हराय नमः ॐ अमिताय नमः ॐ नित्यानपायिने नमः ॐ सूत्रवती जया समेत ॐ श्री जयायै विश्वक्षेनाय नमः अक्षतान् समर्पयामि ॐ अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सूत्रवती जया सहित श्री विश्वक्सेनाय नमः धूपं दर्शयामि अहमस्मि प्रथमजातस्य पूर्वं देवेभ्यो अमृतस्य नाभिः सूत्रवती जया सहित श्री विश्व सूत्रवती जया सहित श्री विश्वक्सेनाय नमः दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि अग्नायाहि वीतये गृणानो हव्यदातये अर्चना कैङ्कर्य सावल्यता सिद्ध्यर्थं सर्वशान्त्यर्थं स्वामिनः काश्मीर फलनिवेदनं समर्पयामि ॐ ॐ नमो नारायणाय ॐ नमो नारायण नमो नारायणाय ताम्बूलादि सर्वोपचारान् समर्पयामि मङ्गलं भगवान् कृष्णो मङ्गलं मधुसूदना मङ्गलं पुण्डरीकाक्ष मङ्गलं गरुडध्वजा सूत्रवती जया सहित श्री विश्वक्सेनाय नमः नीराजं दर्शयामि आचमनीयं समर्पयामि हनुमत् सीता लक्ष्मण समेत रामचंद्र स्वामी की जय गोविंद विश्वक्षेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात् सूत्रवती जया समेत श्री विश्वक्षेनाय नमः वेदोक्त दिव्य सुवर्ण मंत्र पुष्पाणं समर्पयामि अनया ध्यानावाहनादि पूजया भगवान् सर्वात्मकः सूत्रवती जया सहित श्री विश्वक्सेनः सुप्रीतः सुप्रसन्नः वरदो भवतु उत्तरे शुभकर्मण्य विघ्नमस्तुत्र भवन्तु देवयो पादयो निक्षिप्य श्री विश्वक्षेन प्रसाद भक्तजनयो शिरसा धारयेत् वनमाली गदी शाङ्की शङ्की चक्री जनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानस्य चन्दयत्र पूर्वे साध्याः सन्ति देवाः शोभनार्थं क्षेमाय पुनरागमनाय च ॐ धारासु सप्तसु च मानसेषु सरस्सरित्सु परिपूरितेषु प्रतिपादयस्ये गुणाभं दत्ताघं सुचरघं सुशर्मा इदमापः शिवा शिवदमा शान्ता शान्तदमा शुभा शुभदमाः पूताः पूतदमाः पुण्याः पुण्यतमा मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायनं ब्रह्मणा संहृतं यच्च मन्त्रबोधं शुभावहं कावेरी गङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याताः पञ्चगङ्गाः प्रकीर्तिताः कुम्भेऽस्मिन् साफल्यं कुरु कर्मसु क्षराजसमद्भूता शाखाया पल्लवत्पतः युष्मान् कुम्भे ह्यर्पयामि सर्वदोषापनुत्तये नालिकेन समुद्भूता त्रिनेत्रहरसम्मता शिक्षया दुरितं सर्वं पापं पीडां च मेनुदा सहिरत्नानि दासुसे सुवादिसवितामगः भागं चित्रमेमहे करके पाञ्चभौतिकमावाहयामि जले सर्वतीर्थजलमावाहयामि गङ्गादि सर्वतीर्थजलाय नमः पुष्पेणासनं परिकल्पयामि गङ्गादि सर्वतीर्थजलाय पाद्यं नमः समर्पयामि गङ्गादि सर्वतीर्थजलाय अर्घ्यं नमः समर्पयामि गङ्गादि सर्वतीर्थजलाय नमः आचमनीयं समर्पयामि गङ्गादि सर्वतीर्थजलाय नमः मन्त्रस्नानं समर्पयामि गङ्गादि सर्वतीर्थजलाय नमः लोदेन विमृजामि गङ्गादि सर्वतीर्थजलाय नमः
प्लोतवस्त्रोत्तरीयाद्यलङ्करणार्थम् आभरणार्थम् अक्षतान् समर्पयामि ओम गंगाधर सर्वतीर्थजलाय दिव्यश्री चन्दनं समर्पयामि ओम वरुणाय नमः ॐ प्रजेदसाय नमः ओम चस्पतये नमः ॐ रक्ताम्बरधराय नमः गंगाधर सर्वतीर्थजलाय नमः नानाविधपुष्पाणि पूजां समर्पयामि गंगाधर सर्वतीर्थजलाय नमः दिव्यधूपमाग्रापयामि धूपं दर्शयामि ओम गंगाधर सर्वतीर्थजलाय नमः दीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि गंगाधर सर्वतीर्थजलाय नमः अर्चना कैङ्कर्यसावल्यसिद्ध्यर्थं साङ्ख्यद्धं भगवदध्यद्धं मार्धनारिकेलशीतकदलीफलफलो भारनिवेदनं परिकल्पयामि ओम नमो नारायणाय ओम नमो नारायण नमो नारायणाय मुखसिद्ध्यर्थं ताम्बूलादि सर्वोपचारान् समर्पयामि श्रियः कान्ताय कल्याणाय श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् गंगादि सर्वतीर्थजलाय नमः नीराजनं दर्शयामि गोविन्द गंगादि सर्वतीर्थजलाय नमः सर्वोपचारान् समर्पयामि अद्य पूर्वोक्ते विशेषविशिष्टायां स्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य अखिलहेय प्रत्यनेक कल्याणगुणाकरस्य अवाप्त समस्तकामस्य निखिल जगदुद्भवस्थिति संहार कारणस्य सर्वकैङ्कर्यानुरक्तभुजगशयनशायिनः सर्वज्ञस्य सर्वशक्तेः सर्वनियामकस्य श्रीवैखानस प्रशंस्यमान पंचविधव्यूहात्मकस्य साधुजनप्रार्थना सार्थकीकरणचरणवैभवोद्भासितस्य सेव्यमान मुनिजन हृदयारविन्दनिवासरसिकस्य सकल प्रशमन स्वश्रेयस प्रधान चतुर सुलभ परार्चावतारधारिणः परमपुरुषस्य वासिष्ठमैत्रावरणकौण्डिन्यत्रयार्षय्य प्रवरान्वित वसिष्ठसगोत्रोद्भवस्य हनुमत्सीतालक्ष्मणसमेत रामचन्द्रस्वामी देवतामुद्दिश्य हनुमत्सीतालक्ष्मणसमेत रामचन्द्रस्वामी देवता प्रीत्यर्थं लोककल्याणार्थम् अस्मिन् दिने सायाह्ने करिष्यमाणस्य स्वामिनः वैवाहिक कल्याण महोत्सव कर्मणि स्थलशुद्ध्यर्थम् आत्मशुद्ध्यर्थं द्रव्यशुद्ध्यर्थं न्यूनातिरिक्तदोषनिवृत्तिद्वारा कर्म साफल्यार्थं भवद्भिरनुज्ञातः सुपुण्याहं करोमि स्वस्ति सुप्रोक्षितमस्तु प्रजापतिः प्रियतां प्रजापतिः शाम्यं तु घोराणि शाम्यं तु पापानि शाम्यं तु ईतयः शुभानि वर्धन्तां ॐ अतो देवावं तु नो यतो विष्णुर्विचक्रमे इदं विष्णुर्विचक्रमे त्रेधा निददे पदं समोढमस्य वागन्धरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पसे इन्द्रस्य युज्यस्य तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः तद्विप्रासो विपन्यवो जागृवां सत्समिं धते विष्णोर्यत्परमं पदं संवासिञ्चा मेजुषा प्रजामाजुर्धनञ्च बृहस्पतिप्रसादा यजमानहमारिषत् सुजीवो हव्या मरुतः शुचि नागुं शुचिगुं हिनों यद्भरगुं शुचिभ्यः अर्जेन सत्यमृतशाप आयन् विजन्मानः सुजयपावका द्रविणोदा द्रविणसस्तुरस्य द्रविणोदा सनरस्य प्रयं सतो द्रविणोदा वीरवते मिषन्ना द्रविणोदारा आसते दीर्घमायुः सविता पश्चातात् सविता पुरस्तात् सवितोतरात्तात् सविता धरात्तातो सवितानः स्वपदु सर्वदा आदिं सवितानो रासतान् दीर्घमायुः नवो नवो भवति जायमानो जग्रे भागं देवेभ्यो विददात्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः विद्युन्मयापदं तेतविद्योद्धरं ते मे अप्याकाम्यानि निश्चो अपोनर्यः सुजातः प्रोर्वसे स्थिरत दीर्घमायुः शतं जीव शरदो वर्धमानः शतं हेमन्तां शतमु वसन्ता शतमिन्द्राग्ने सविता बृहस्पतिः शतायुषा हविषेमं पुनर्दुः अष्टौ
देवा वसवः सोम्यासश्चतस्रो देवीरजरास्रविष्ठा यज्ञं वान्तरजसः परस्तात् संवत्सरेण ममृतग् स्वस्ति हिरण्यरूपः स हिरण्यसन्द्रुगपां न पात्सेदु हिरण्यवर्णः हिरण्ययात् पर्योने निषद्या हिरण्यनादत्सन्नमस्मै अध्यामस्तोमं सनुयाम वाजमानो मन्त्रं सरधेहोपयातं युषोनवक्वं मदगोस्वन्तरा भूतांस अश्विनो आहारशन्त्वामिदं त्वा पुनरागाः पुनर्नवा सर्वाङ्गे सर्वं ते चक्षुः सर्वमायुश्च देविदम् अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदया वाचं विष्णुं सरस्वतीं सवितारं च वाजिना सोमगुं राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिम् इन्द्रावरुणा सौमनसमतृप्तं राजस्पोषं यजमानेषु धत्तं प्रजान् पुष्टिबोधमस्मासु दत्तं दीर्घायुत्वाय प्रतिरतनाय श्रिये जातश्रिय आनिर्याय श्रियं वयो जरितृभ्यो ददाति श्रियं वसानामृतमायन् भवन्तु सत्या समिधामि तद्रो या गुङ्गूर्यासिनी वालीया राकाया सरस्वती पवोतये वरुणानि स्वस्तये यस्त्वा हृदा कीरिणा मन्यमानो मर्त्यं मर्त्योजो हवीमि ध्यातवेदो यशो अस्मासु देहि प्रजाभिरग्ने मरुत्तमस्य यस्मै त्वगुं सुकृते जातवेदवुलोकमग्ने कृणवस्योनम् अश्विनगं सपुत्रिणं वीरवन्तं गोमन्तकं वयं नसते स्वस्ति नर्यं प्रजां मे गोपायामृतत्वाय जीवसे जातां जनिष्यमानां च अमृते सत्ये प्रतिष्ठिता पुत्रामाणं पृथिवीं द्यामनेहसगुं सुशर्माणमदितिगुं सुप्रणीतिं दैवीं नाभग्स्वरितामनागमस्त्रमन्तमारुयेम स्वस्तये शतायुधाय शतवीर्याय शतोतये भीमातिशाहे शतं जनः शरदो अधीतानिन्द्रो मे सदति दुरितानि विश्वा दक्षिणावतामि दिमानि चित्रा दक्षिणावतां दिवि सूर्यासः दक्षिणावन्तमभजं भजन्ते दक्षिणावन्तप्रतिरन्त आयु भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गैस्तवाहं स्वस्तनोभिर्व्यसेम देवहितं यदायुः शतमिन्नु शरदोऽन्ति देवा यत्रा नश्चक्राजरसं तनूना पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषदायत्वन्तो अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं यत्पुण्यं नक्षत्रं दद्वत्कुर्वीतोपव्युषं यथा वे सूर्य उदेति अधनक्षत्रं नैति यावति तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वीत यत्कार्यस्यात् पुण्याः एव कुरुते ॐ ॐ ॐ हनुमत् सीता लक्ष्मण समेत रामचंद्र स्वामी देवता प्रीत्यर्थं लोक कल्याणार्थम् अस्मिन् दिने सायाह्ने करिष्यमाणस्य स्वामिनः वैवाहिक कल्याण महोत्सव कर्मणि करिष्यमाणस्य सर्वकर्मसु ओं पुण्याहं भवन्तो भ्रवन्तु ओम पुण्याः क्रियमाणे अस्मिन् दिने करिष्यमाणस्य भगवत् कर्मणि ओं पुण्याहं भवन्तो भ्रवन्तु ओम पुण्याः क्रियमाणे अस्मिन् दिने करिष्यमाणस्य भगवत् कर्मणि ओं पुण्याहं भवन्तो भ्रवन्तु ओम पुण्याः ओं स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदा स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु ओं ओं हनुमत् सीता लक्ष्मण समेत रामचंद्र स्वामी देवता प्रीत्यर्थं लोक कल्याणार्थम् अस्मिन् दिने सायाह्ने करिष्यमाणस्य स्वामिनः वैवाहिक कल्याण महोत्सव कर्मणि करिष्यमाणस्य सर्वकर्मसु भोगु स्वस्ति भवन्तो भ्रवन्तु भोगु स्वस्ति अस्मिन् दिने करिष्यमाणस्य भगवत् कर्मणि भोगु स्वस्ति भवन्तो भ्रवन्तु भोगु स्वस्ति अस्मिन् दिने करिष्यमाणस्य भगवत् कर्मणि भोगु स्वस्ति भवन्तो भ्रवन्तु भोगु स्वस्ति अध्यास्म हव्यैर्नमसोपसद्य मित्रं देवं मित्रधेयन्नोऽस्तु शतं जीवेम शरदः सवीराः त्रीणि वै देवानां वृद्धानि त्रीणि छन्द
छन्दागुं सित्रीणि सवनानि त्रयैवे लोकाः अध्यामेव तद्वीर्य एषु लोकेषु प्रतिष्ठति ओम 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 हनुमत् सीता लक्ष्मण समेत रामचंद्रस्वामी देवता प्रीत्यर्थं पूर्वसंकल्पविधानेन एवं विशेषण विशिष्टायाम् अस्यां शब्दो पूर्वोक्तगोत्राय यजमानाय सह कुटुम्बानां क्षेमस्थैर्य धैर्यवीर्य विजयाभयायुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थम् अस्मिन् ग्रामे स्थितानां प्रजानां ब्राह्मणादि सर्ववर्णानां सर्वेषां भक्तजनानां च व्याधिचोरभयदुर्भिक्षाणां वृष्टिराजपादादि सर्वोपद्रवशान्त्यर्थं राजा राष्ट्रग्राम यजमानाचार्यार्चकपाचकप्रचारकाभिवृद्ध्यर्थं हनुमत् सीता लक्ष्मण समेत रामचंद्रस्वामिनः अनुग्रहसिद्ध्यर्थम् अस्मिन् दिने सायाह्ने करिष्यमानस्य स्वामिनः वैवाहि कल्याण महोत्सव कर्मणि करिष्यमानस्य सर्वकर्मसु ओमर्थिं भवन्तो भ्रुवन्तु त्रिमाने अस्मिन् दिने करिष्यमानस्य भगवत् कर्मणि ओमर्थिं भवन्तो भ्रुवन्तु त्रिमाने अस्मिन् दिने करिष्यमानस्य भगवत् कर्मणि ओमर्थिं भवन्तो भ्रुवन्तु अर्थे समृद्धिः पुण्याहं समृद्धिः ओम आपोहिष्टामयो भवस्तान ऊर्जे दधातना मोरसस्तस्य भाजयते हनः मामवोजक्षयाय जन्मथा ओम हिरण्यवर्णासुतयः पावकायासु जातः कश्यपोयाश्विन्द्रः गर्भं तदिरे विरूपास्तान आपश्यक्तुस्योनापवन्तो या सागुं राजा वरुणो याति मध्ये सत्यान् मृतयवपश्यञ्जनानाम् स्तुतयो याः पावकास्तान आपश्यक्तुस्योनापवन्तो यासां देवादिव गृह्णन्ति भक्षं यान्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्त शुक्रास्तान आपश्यक्तस्यानाभवन्तु शिवेन मा चक्षुषा पश्यता पश्यवया तनुवोपस्पृशतत्वचं मे सर्वागं अग्निगमनक्षुषदो वेगो वैवज्जो बलमोदो निदत्ता यदतः सम्प्रयतिरहावनदताहते तस्मादानत्यो नामस्तथा वो नामानि चिन्दवः यत्प्रेषिता वरुणेन तास्सि भगं समवल्गता तदाप्नोदिन्द्रो वो यतेस्तस्मादापो अनुस्तना अपकामग्गुस्यन्दमाना विवरतवो हिकम् इन्द्रस्तस्माद्वान्नामवोहितम् एको देवोऽप्यतिष्ठत्स्यन्दमाना यथा वशम् उदानि शर्महि